सुखमात्यन्तिकं यत्तत् सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियम् बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायम् वेत्ति यत्र न चैवायम् स्थितश्चलति तत्त्वतः स्थितश्चलति तत्त्वतः यं लब्ध्वा चापरं लाभम् यं लब्ध्वा चापरं लाभम् मन्यते नाधिकं ततः मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते गुरुणापि विचाल्यते तं विद्याद् दुःखसंयोग तं विद्याद् दुःखसंयोग वियोगं योगसञ्जितम् वियोगं योगसञ्जितम् स निश्चयेन योक्तव्यो स निश्चयेन योक्तव्यो योगो निर्विण्ण चेतसा योगो निर्विण्ण चेतसा संकल्प प्रभवान् कामान् संकल्प प्रभवान् कामान् त्यक्त्वा सर्वानशेषतः त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामम् मनसैवेन्द्रियग्रामम् विनियम्य समन्ततः विनियम्य समन्ततः शनैः शनैरुपरमेत् शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यैतत् ततस्ततो नियम्यैतत् आत्मन्येव वशं नयेत् आत्मन्येव वशं नयेत् प्रशान्तमनसं ह्येनम् प्रशान्तमनसं ह्येनम् योगिनं सुखमुत्तमम् योगिनं सुखमुत्तमम् उपैति शान्तरजसम् उपैति शान्तरजसम् ब्रह्मभूतमकल्मषम् ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानम् युञ्जन्नेवं सदात्मानम् योगी विगतकल्मषः योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते अत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि तस्याहं न प्रणश्यामि स च मे न प्रणश्यति स च मे न प्रणश्यति सर्वभूतस्थितं यो मां सर्वभूतस्थितं यो मां भजत्येकत्वमास्थितः भजत्येकत्वमास्थितः। सर्वथा वर्तमानोऽपि। सर्वथा वर्तमानोऽपि। स योगी मयि वर्तते। स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र। आत्मौपम्येन सर्वत्र। समं पश्यति योऽर्जुन। समं पश्यति योऽर्जुन। सुखं वा यदि वा दुःखं। सुखं वा यदि वा दुःखं। स योगी परमो मतः। स योगी परमो मतः। अर्जुन उवाच। अर्जुन उवाच। योऽयं योगस्त्वया प्रोक्तः। योऽयं योगस्त्वया प्रोक्तः। साम्येन मधुसूदन। साम्येन मधुसूदन। एतस्याहं न पश्यामि। एतस्याहं न पश्यामि। चञ्चलत्वात् स्थितिं स्थिराम्। चञ्चलत्वात् स्थितिं स्थिराम्। चञ्चलं हि मनः कृष्ण। चञ्चलं हि मनः कृष्ण। प्रमाथि बलवद्दृढम्। प्रमाथि बलवद्दृढम्। तस्याहं निग्रहं मन्ये। तस्याहं निग्रहं मन्ये। वायोरिव सुदुष्करम्। वायोरिव सुदुष्करम्। श्रीभगवानुवाच। श्रीभगवानुवाच। असंशयं महाबाहो। असंशयं महाबाहो। मनो दुर्निग्रहं चलम्। मनो दुर्निग्रहं चलम्। अभ्यासेन तु कौन्तेय। अभ्यासेन तु कौन्तेय। वैराग्येण च गृह्यते। वैराग्येण च गृह्यते। असंयतात्मना योगो। असंयतात्मना योगो। दुष्प्राप इति मे मतिः। दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता। वश्यात्मना तु यतता। शक्यो वाप्तुमुपायतः। शक्यो वाप्तुमुपायतः। अर्जुन उवाच। अर्जुन उवाच। अयति श्रद्धयोपेतो। अयति श्रद्धयोपेतो। योगाच्चलितमानसः। योगाच्चलितमानसः। अप्राप्य योगसंसिद्धिम्। अप्राप्य योगसंसिद्धिम्। कां गतिं कृष्ण गच्छति। कां गतिं कृष्ण गच्छति। कच्चिन्नो भयविभ्रष्टः। कच्चिन्नो भयविभ्रष्टः। छिन्नाभ्रमिव नश्यति। छिन्नाभ्रमिव नश्यति। अप्रतिष्ठो महाबाहो। अप्रतिष्ठो महाबाहो। विमूढो ब्रह्मणः पथि। विमूढो ब्रह्मणः पथि। एतन्मे संशयं कृष्ण। एतन्मे संशयं कृष्ण। छेत्तुमर्हस्य शेषतः। छेत्तुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य। त्वदन्यः संशयस्यास्य। छेत्ता न ह्युपपद्यते। छेत्ता न ह्युपपद्यते। श्रीभगवानुवाच। श्रीभगवानुवाच। पार्थ नैवेह नामुत्र। पार्थ नैवेह नामुत्र। विनाशस्तस्य विद्यते। विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित्। न हि कल्याणकृत् कश्चित्। दुर्गतिं तात गच्छति। दुर्गतिं तात गच्छति। प्राप्य पुण्यं। पुण्यकृतां लोकान्। प्राप्य पुण्यकृतां लोकान्। उषित्वा शाश्वतीः समाः। उषित्वा शाश्वतीः समाः। शुचीनां श्रीमतां गेहे। शुचीनां श्रीमतां गेहे। योगभ्रष्टोऽभिजायते। योगभ्रष्टोऽभिजायते। अथवा योगिनामेव। अथवा योगिनामेव। कुले भवति धीमताम्। कुले भवति धीमताम्। एतद्धि दुर्लभतरम्। एतद्धि दुर्लभतरम्। लोके जन्म यदीदृशम्। लोके जन्म यदीदृशम्। तत्र तं बुद्धिसंयोगम्। तत्र तं बुद्धिसंयोगम्। लभते पौर्वदेहिकम्। लभते पौर्वदेहिकम्। यतते च ततो भूयः। यतते च ततो भूयः। संसिद्धौ कुरु नन्दन। संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव। पूर्वाभ्यासेन तेनैव। ह्रियते ह्यवशोऽपि सः। ह्रियते ह्यवशोऽपि सः। जिज्ञासुरपि योगस्य। जिज्ञासुरपि योगस्य। शब्दब्रह्माति वर्तते। शब्दब्रह्माति वर्तते। प्रयत्नाद्यतमानस्तु। प्रयत्नाद्यतमानस्तु। योगी संशुद्ध किल्बिषः। योगी संशुद्ध किल्बिषः। अनेक जन्म संसिद्धः। अनेक जन्म संसिद्धः। ततो याति परां गतिम्। ततो याति परां गतिम्। तपस्विभ्योऽधिको योगी। तपस्विभ्योऽधिको योगी। ज्ञानिभ्योऽपि मतोऽधिकः। ज्ञानिभ्योऽपि मतोऽधिकः। कर्मिभ्यश्चाधिको योगी। कर्मिभ्यश्चाधिको योगी। तस्माद्योगी भवार्जुन। तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषाम्। योगिनामपि सर्वेषाम्। मद्गतेनान्तरात्मना। मद्गतेनान्तरात्मना। श्रद्धावान् भजते यो माम्। श्रद्धावान् भजते यो माम्। स मे युक्ततमो मतः। स मे युक्ततमो मतः। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुन संवादे। श्रीकृष्णार्जुन संवादे। आत्मसंयमयोगो नाम। आत्मसंयमयोगो नाम। षष्ठोऽध्यायः।